नमो नमः। सर्वेषां हार्दं स्वागतम्। केन्द्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केन्द्रम्। एतस्य संस्कृत भाषा दक्षता पाठ्यक्रम वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। मम ध्वनिः स्पष्टः अस्ति खलु? आम्। समीचीनम्। संस्कृत भाषा दक्षता पाठ्यक्रम वर्गे संस्कृत व्यवहार प्रदीपः पुस्तकं द्वितीयः स्तबकः प्रथमः पाठः अजन्त हलन्त शब्दानां द्वितीया विभक्तिः पाठ्यबिन्दुः। गतवर्गे वयम् अजन्त शब्दानां द्वितीया विभक्त्याः उदाहरणानि पठितवन्तः। भक्तः ऋषि प्रणमति वाक्यं शुद्धं कृत्वा वदन्तु। कः वदति? भक्तः ऋषि प्रणमति। भक्तः ऋषिं प्रणमति। भक्तः ऋषिं प्रणमति। द्विवचने बहुवचने च भक्तः ऋषि प्रणमति। बहुवचने भक्तः ऋषीन् प्रणमति। सुंदरम, बहु उत्तमम्। हाँ, द्विवचने ऋषि शब्दस्य विभक्तिः क्षम्यताम्, एकवचने द्विवचने बहुवचने च द्वितीया विभक्तिः ऋषिं ऋषि ऋषीन्। सुंदरम। माता शिशु लालयति। अन्यः कः उत्तरं वदति? माता शिशु लालयति। माता शिशुं लालयति। द्विवचने बहुवचने माता शिशु लालयति। माता शिशून् लालयति। सुंदरम, बहु उत्तमम्। भगिनी विक्रेतृ मूल्यं पृच्छति। भगिनी विक्रेतारं मूल्यं पृच्छति। द्विवचने बहुवचने भगिन्यौ विक्रेतारं मूल्यं पृच्छतः। सुंदरम। भगिन्यः विक्रेतारं मूल्यं पृच्छन्ति। ओ, एवं वा? अहं वदामि। वदतु, स्वागतम्। भगिनी विक्रेतारं मूल्यं पृच्छति। भगिनी विक्रेतारौ मूल्यं पृच्छति। भगिनी विक्रेतॄन् मूल्यं पृच्छति। सुंदरम। क्षम्यतां महोदय, विस्मृतवती। प्रश्नस्य उत्तरं सम्यक् अस्ति, किन्तु सन्दर्भः कः चलति इति द्रष्टव्यम्। द्वितीया विभक्तिः। हाँ, अजन्त हलन्त शब्दानां द्वितीया विभक्तिः। अत्र अजन्त शब्दानां द्वितीया विभक्तिः आवश्यकी। अतः द्विवचनं बहुवचनं अपि द्वितीयायाः। भगिनी शब्दस्य द्विवचनं न कुर्वन्ति, दोषः नास्ति। पाठ्यबिन्दुः अस्ति विक्रेतृ, तो विक्रेतारं विक्रेतारौ विक्रेतॄन्। कदाचित् परीक्षा काले अथवा अन्यत्र अपि एवं संभावना भवति यत् भगिनी शब्दस्य द्विवचनं वदामि अथवा विक्रेतृ। तर्हि सूचनां सम्यक् पठन्तु अथवा सन्दर्भं पश्यन्तु। सन्दर्भः सम्मुखे अस्ति तर्हि चिन्ता न भवति। उत्तमः प्रयत्नः। अस्तु, अधुना वयम् अग्रे पठामः। विक्रेतृ शब्दस्य द्वितीया विभक्तिं कः वदति? केवलं विक्रेतृ शब्दस्य द्वितीया विभक्तिः। अहं वदामि वा अश्विनी? अश्विनी महोदय, स्वागतम्। प्रथमां द्वितीयां विभक्तिद्वयमपि वक्तुं शक्नोति।
आम् प्रथमापि प्रथमा विभक्ति विक्रेता विक्रेतारौ विक्रेतारः। द्वितीया विभक्ति विक्रेतारं विक्रेतारौ विक्रेतॄन्। सुन्दरं, बहु उत्तमम्। अक्षय महोदय अपि चैट बॉक्स मध्ये लिखितवान् अस्ति। अहम् एकदा स्क्रीन् दर्शयामि। सर्वेषु स्क्रीन् मध्ये, सर्वेषु कीबोर्ड मध्ये अत्र दीर्घ ऋकारः न भवति, किन्तु कुत्रचित् कुत्रचित् भवति। मम अत्र स्क्रीन् मध्ये अहं दर्शयामि, मम कीबोर्ड मध्ये दीर्घ ऋकारस्य व्यवस्था अस्ति। गूगल कीबोर्ड एव अस्ति एतत्, मोबाइल सपोर्टेड कीबोर्ड अस्ति। पश्यन्तु, अत्र अधः पश्यन्तु, प लिखितः अस्ति। अ क ट प, प लिखितमस्ति, तस्य अधः एक चतुर्थ अर्थात चतुर्णाम अंकेषु एषः प्रथमः फलकः। तत्र क्लिक करोमि, द्वितीय फलकः आगच्छति, तृतीय आगच्छति। क्षम्यतां, पुनः दर्शयामि। अत्र द्वितीय फलके एते संयुक्त अक्षराणि एतानि सन्ति, एते संयुक्त वर्णाः सन्ति। ज ञ मिलित्वा, त र मिलित्वा, स ट ष्ट, एतादृशानि अक्षराणि सन्ति। ङ तथा ञ अपि अत्रैव मिलति। सर्वेषां कीबोर्ड भिन्नं भिन्नं भवितुम् अर्हति। तृतीय फलके अपि संयुक्त अक्षराणि सन्ति। चतुर्थे अपि पश्यामः किं किम् अस्ति। केचन विशिष्टाः वर्णाः, कानिचन विशिष्टानि अक्षराणि। पश्यन्तु, अत्र लृ अक्षरस्य अपि एते दीर्घं दत्तवन्तः। वस्तुतः न भवति, किन्तु सम्यक् बोधः नास्ति प्रायः एतेषां संस्कृतव्याकरणस्य। किन्तु अन्यवर्णानां ते प्रयत्नं कृतवन्तः। अकारस्य अपि लेखनशैलीं भिन्नां कृतवन्तः। अ अस्ति तस्य स्वरित अक्षरः अ आ, तथा अधः रेखा अस्ति, नीचे जो लाइन है अ एषा अनुदात्त इति चिह्नम् अस्ति। एतेषाम् आवश्यकता नास्ति, किन्तु कोणे पश्यन्तु, रु दीर्घ रु, तस्य मात्रा। तर्हि एवं कुत्रचित् सम्भवति भवतां कीबोर्ड मध्ये विशिष्ट स्थाने कुत्रचित् ऋकारस्य मात्रा सम्भवति, अतः तदपि द्रष्टुं शक्नुवन्ति। नास्ति तर्हि चिन्ता नास्ति, नो चेत् एकत्र अहं लिखितवान् अस्मि, एतां मात्रां स्व एकस्मिन् सन्देशे लिखित्वा कॉपी पेस्ट कृत्वा स्थापयन्तु। इतः भवन्तः उपयोगं कर्तुं शक्नुवन्ति ऋकारस्य। लेखनसमये आवश्यकता भवति तर्हि इतः कॉपी पेस्ट कर्तुं शक्नुवन्ति। अहं प्रेषितवान् तत्। समीचीनम्। मातृशब्द पितृशब्द, पितृशब्दस्य द्वितीया विभक्तिं कः वदति? पितरं पितरौ पितॄन्। प्रथमां द्वितीयां विभक्ति द्वयमपि वदतु, तेन तस्यापि पुनरावर्तनं भवति। चलति। पिता पितरौ पितरः प्रथमा, पितरं पितरौ पितॄन् द्वितीया। सुन्दरं, बहु उत्तमम्। अग्रे चलामः। स्त्रीलिंग शब्दस्य ऋकारान्त शब्दस्य द्वितीया विभक्तिः। ऋकारान्त स्त्रीलिंग शब्दस्य द्वितीया विभक्ति। स्वश्रु शब्दस्य स्वसा स्वसारौ स्वसारः प्रथमा, स्वसारं स्वसारौ स्वश्रुः द्वितीया। स्वसारं स्वसारौ स्वश्रुः द्वितीया। सुन्दरं, बहु उत्तमम्। मातृशब्दस्य द्वितीया विभक्तिः।
माता महोदय मातरौ मातरः प्रथमा मातरं मातरौ मातृः द्वितीया मातृ रु दीर्घः कार्य मातृः द्वितीया मा अपि दीर्घः अस्ति एव किन्तु विशेषम् अवधानम् अत्र आवश्यकं ऋकारः दीर्घः मातृः द्वितीया सुन्दरं बहु उत्तमम् ईकारान्त पुल्लिंग शब्दस्य द्वितीया तथा ईकारान्त स्त्रीलिंग शब्दस्य द्वितीया कः वदति ह्रस्व इकारान्त पुल्लिंग द्वितीया तथा ह्रस्व इकारान्त स्त्रीलिंग द्वितीया प्रथमा विभक्तिमपि वदतु द्वितीयामपि पूर्णं कः वदति ऋषिः ऋषि ऋषयः प्रथमा ऋषिं ऋषि ऋषीन् द्वितीया सुन्दरं समीचीनम् ईकारान्त स्त्रीलिंग शब्दः एकः मतिः मति स्वागतम् मतयः प्रथमा मतिं मति समीचीनं सुन्दरं मतयः द्वितीया मतिं मति बहुवचने किं मति मतयः मतिः है ना? मतिः तीः आमां मतिः मतिं दीर्घ। मत मति मतिः तर्हि प्रथम पञ्चरूपाणि सन्ति एकवचनं द्विवचनं बहुवचनं प्रथमायाः एकवचनं तथा द्विवचनं द्वितीयायाः अत्र पर्यन्तं पुल्लिङ्गे स्त्रीलिङ्गे भेदः नास्ति ऋषिं ऋषि ऋषि क्षम्यतां ऋषिं ऋषि ऋषीन् नकारः भवति ऋषीन् नकारः मतिं मति मतिः अत्र विसर्गः तर्हि ऋषिः अथवा मतिः अत्र ज्ञानं कथं भविष्यति तस्य विशेषणस्य आधारेण अथवा सर्वनाम शब्दस्य एषः ऋषिः एषा मूर्तिः एतौ ऋषि एते मती एते ऋषयः एताः मतयः एतं ऋषिम् एषः शब्दस्य द्वितीया एकवचनम् एतं ऋषिम् एतां मूर्तिम् एतौ ऋषि एते मूर्ति अवगच्छन्ति एकं पुल्लिङ्गं वदामि एकं स्त्रीलिङ्गम् अवगमनं भवति खलु आम् आम् एतान् ऋषीन् एताः विसर्गः अत्रापि पश्यन्तु विसर्गः अस्ति एताः मूर्तिः एवमेव उकारान्त ऋकारान्त अन्यत्रापि भवति एतत् शब्द सर्वनाम अस्ति तस्य प्रयोगः भवतु संख्यावाचक विशेषणं भवतु अथवा अन्यत् किमपि श्रेष्ठः ऋषिः श्रेष्ठा मूर्तिः इकारान्त उकारान्त बोधस्य परिवर्तनम् अथवा प्रयोजनम् अत्र अपि परिवर्तनं भवति एषः मूर्तिः न भवति किमर्थम् अत्र उपयोगः भवति इकारान्त स्त्रीलिङ्ग शब्दः इति एषा ऋषिः इति न भवति किमर्थम् ऋषि शब्दः पुल्लिङ्गः एषः ऋषिः श्रेष्ठः ऋषिः उत्तमः ऋषिः प्राचीनः ऋषिः एवं विविधानि विशेषणपदानि भवन्ति तेषां प्रयोगसमये अपि लिङ्गबोधस्य आवश्यकता भवति एषः मूर्तिः श्रेष्ठः मूर्तिः उत्तमः मूर्तिः एवं रूपाणि भवन्ति वा
सम्भवन्ति वा? एकः मूर्ति किमर्थं न भवति? मूर्ति स्त्रीलिंग अस्ति। मूर्ति शब्दः स्त्रीलिङ्गे, एषः श्रेष्ठः, एते सर्वे शब्दाः पुल्लिङ्गे। अतः विशेषणस्य यदा प्रयोगं कुर्मः तदा तस्य आवश्यकता भवति लिङ्गबोधस्य। अतः एतदपि अवधाने स्थापयामः। तर्हि पञ्च रूपाणि सन्ति प्रारम्भिक, तत्र रूपस्य समानता अस्ति, किन्तु विशेष्य विशेषणमाध्यमेन संख्याविशेषणम् अथवा सर्वनाम द्वारा तत्र एतस्य भेदः अवगतः भवति, स्पष्टः भवति यदि प्रयोगः अस्ति। समीचीनम्। अस्तु, अग्रे चलामः। उकारान्त स्त्रीलिङ्ग, उकारान्त पुल्लिङ्ग। प्रथमम् उकारान्त पुल्लिङ्ग शब्दस्य रूपाणि प्रथमा द्वितीया, अनन्तरम् उकारान्त स्त्रीलिङ्ग शब्दस्य रूपाणि। कः श्रावयति? अहं वदन् हाँ, वदतु। महोदय, स्वागतम्। गुरुः, गुरु, गुरवः प्रथमा, गुरुं, गुरु, गुरून् द्वितीया। समीचीनं, सुन्दरं। स्त्रीलिङ्गे उकारान्त स्त्रीलिङ्ग शब्दः अस्ति वा स्मरणे? तनु, तनु, समीचीनं। तनुः, तनु, तनवः, तनु, तनु, तनुः सुन्दरं, बहु उत्तमं, द्वितीया। समीचीनं। पश्यन्तु, उच्चारणे किञ्चित् इतोपि वयं ध्यानं कर्तुं शक्नुमः। अधुना भवती दीर्घम् उक्तवती, किन्तु किञ्चित् अस्माकम् अवधानम् आवश्यकं। दीर्घं कुत्र करणीयं? तनूं, त दीर्घः भवति अथवा नु इति अवधानं कुर्मः। तनुं, तनू, तनूः, नु दीर्घः करणीयः। गुरुं, तर्हि गु दीर्घः अस्ति। गुरुं, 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 गुरु, रु दीर्घः। शिशु, शिशुं, तर्हि शी दीर्घः भवति। शिशु, आं महोदय। शिशु, तर्हि शी दीर्घः अस्ति, किन्तु शिशुं, शिशु, शिशून्। एकवारं पुनः प्रयत्नं करोति वा? शिशु शब्दः पुल्लिङ्गे। स्वागतम्। शिशुः, शिशुः, शिशु, शिशवः, शिशुं, शिशु, शिशून् द्वितीया। सुन्दरं, किञ्चित् परिष्कारः अस्ति। द्विवचने पुनः अभवत्। शिशुं, चिन्ता नास्ति, अभ्यासः आवश्यकः। शिशुं, शी दीर्घः नास्ति। शिशुं, शिशुं, शिशु, शिशून्। समीचीनं। एषः अभ्यासः अस्मासु बहुजनानाम् अस्ति। एकः एतत् उदाहरणरूपेण अस्ति। अतः अत्रापि किंचित किंचित वयम अवधानम प्रारंभ कालतः कुर्मः। शुरू से यदि हम यहाँ पर ध्यान देंगे तो अभ्यास वैसा ही होगा जैसा होना चाहिए। तर्हि सर्वेषां कृते एतत् अस्ति। वयं सर्वे अपि स्वस्य उच्चारण समये एतं बिन्दुमपि स्मरामः। शिशुम् एकवारम् अहं वाचयामि, सर्वे अपि वदन्तु, माइक म्यूट कृत्वा एव। अवनी महोदय, भवती अनम्यूट करोतु। भवती वदतु सर्वेषां पक्षतः। शिशुः, शिशु, शिशु, शिशवः, शिशवः प्रथमा, प्रथमा, शिशुं, शिशुं, शिशु, शिशु, शिशून् द्वितीया। शिशून् द्वितीया। बहु उत्तमम्। एवमेव गुरुं, गुरु, गुरून् द्वितीया। गुरुं, गुरु, गुरून् द्वितीया। अधुना स्त्रीलिंग शब्दः तनुः। तनुः
तनु तनवः प्रथमा। तनुः तनु तनवः प्रथमा। सुंदरम, बहु उत्तमम। तनुम तनु तनूः द्वितीया। तनुं तनु तनून् तनूः द्वितीया। स्त्रीलिंग। सॉरी, तनुः तनु पुनः एक। तनु तनु तनुः तनुः द्वितीया। सुंदर। तनूः द्वितीया। तनुः। एवमेव चिन्ता मास्तु, उत्तमः अभ्यासः अस्ति। अभ्यासस्य एव आवश्यकता अस्ति, किन्तु सम्यक् उक्तवती। एवमेव ऋषि शब्दः अस्ति। ऋषि दीर्घः, ऋषिः रु दीर्घः भवति। तर्हि एकवारम् अहम् उच्चारणं कारयामि। ऋषिः ऋषि ऋषयः प्रथमा। ऋषिः ऋषि ऋषयः प्रथमा। अस्तु, पुनः एकवारम् एकमेकम् उच्चारणं कारयामि। ऋषिः ऋषिः ऋषि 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 ऋषिः ऋषिः ऋषि ऋषयः प्रथमा। प्रथम। सुंदर। ऋषिं ऋषिं ऋषि ऋषिं ऋषीन् द्वितीया। द्वितीया। समीचीनं। मूर्तिः, अधुना मूष उ अस्ति, दीर्घः अस्ति, अतः अत्र दीर्घ उच्चारणम् आवश्यकं। मूर्तिः मूर्तिः मूर्ति मूर्ति मूर्तयः प्रथमा। मूर्तयः प्रथमा। मूर्तिं मूर्तिं मूर्ति मूर्ति मूर्तिः द्वितीया। मूर्तिः द्वितीया। सुंदर, बहु उत्तम। एतत् उच्चारणे यदि प्रारम्भतः अवधानं करिष्यामः तर्हि लेखने अपि दोषः न भविष्यति, पठने अपि दोषः न भविष्यति। अभ्यासः तथैव भवति यथा वयं प्रारम्भकालतः कुर्मः। तर्हि उच्चारणे लेखने उभयत्र अपि शुद्धता अपि भविष्यति, स्पष्टता अपि भविष्यति। ऋषिः इत्युक्ते किं, ऋषि इत्युक्ते किं, ऋषयः इत्युक्ते किं, ऋषीन् इत्युक्ते किम्, एतेषां भेदस्य अपि शब्दश्रवणेन अथवा शब्दस्य पठनमात्रेण एव अर्थबोधः भवति। ऋषिः शब्दस्य अर्थः भिन्नः, ऋषयः शब्दस्य अर्थः भिन्नः, ऋषि शब्दस्य अर्थः भिन्नः, ऋषीन् शब्दस्य अर्थः भिन्नः। अवगच्छन्ति खलु? हाँ, स्वल्पः अर्थभेदः अस्ति। ऋषिः इत्युक्ते एकः ऋषिः, ऋषि इत्युक्ते ऋषि द्वयम् अथवा द्वौ ऋषि, संख्याद्वयं। ऋषयः इत्युक्ते बहु। तर्हि अर्थभेदस्य अपि अवगमनं श्रवणेन अथवा पठनमात्रेण भवति। समीचीनम्। सर्वेषां कृते अस्ति एतत्। सर्वे अपि स्वस्य उच्चारणविषये अत्र अवधानं कुर्वन्तु। अस्तु, अधुना वयम् अग्रे चलामः। हलन्तशब्दानां द्वितीया विभक्तिः। हलन्तशब्दानां द्वितीया विभक्तिः वाक्यानि पठामः। कः पठति एतानि वाक्यानि? पृष्ठसंख्या 96 षट्नवतिः। अहं पठामि महोदय आचार्य। आम्, जयश्री महोदया पठतु। स्वागतम्। पृष्ठसङ्ख्या 96। हलन्तशब्दानां द्वितीया प्रयोगाः। अधोलिखितानि वाक्यानि पठत। पुल्लिङ्गे कृष्णः सुहृदं सुदामानम् आलिङ्गति। गोपाः कृष्णबलरामौ सुहृदौ नमन्ति। रामः सुहृदः वानरान् बोधयति।
सुंदरम। सुहृदम। स सुहृदम सुहृदौ सुहृदं सुहृदौ सुहृदः। सुहृदः सुहृदः। समीचीनं। कृष्णः सुहृदम् आलिङ्गति। सुहृदं सः सुहृद कः अस्ति? सुदामा। सुहृदं सुदामानं। कृष्णः सुहृदं सुदामानम् आलिङ्गति। आलिङ्गनं करोति। गोपाः कृष्णबलरामौ सुहृदौ नमन्ति। गोपाः सुहृदौ नमन्ति। कौ सुहृदौ नमन्ति? गोपाः कृष्णबलरामौ सुहृदौ नमन्ति। रामः सुहृदः बोधयति। रामः सुहृदः बोधयति। रामः कान् सुहृदः बोधयति? रामः सुहृदः वानरान् बोधयति। रामस्य सुहृदः वानराः सन्ति। रामः तान् सुहृदः वानरान् बोधयति। द्वितीया विभक्तिः भवति सुहृदं सुहृदौ सुहृदः। अत्र सुहृ ह मध्ये ऋकार अक्षर अस्ति। तस्य उत्तर भारते उच्चारणं रि इति भवति। दक्षिण भारते महाराष्ट्र गोवा प्रदेशे रु इति भवति। ऋकार इव। वस्तुतः उच्चारणं मध्यस्थाने भवति ऋ, किन्तु अत्र स्पष्टता नास्ति। तर्हि यथा भवताम् उदाहरणम् अस्ति तथा अनुवर्तयन्तु। सुहृदं सुहृदौ सुहृदः। रि उच्चारयन्ति तर्हि बहु री इति दीर्घः मास्तु, रु इति बहु भारयुक्तम् अस्ति। सुहृद। समीचीनम्। अग्रे जयश्री महोदय। ग्रामीणः मन्त्रिणं वदति। सभाध्यक्षः मन्त्रिणौ सम्मानयति। प्रधानमन्त्री मन्त्रिणः सम्बोधयति। मन्त्रिणं मन्त्रिणौ मन्त्रिणः। द्वितीया। द्वितीया। सुन्दर। अग्रे राजन शब्द अस्ति। राजन राजा शब्दः। राजा वीआईपी भवति खलु? राजा भवति अथवा वीआईपी भवति? वीआईपी भवति। वीआईपी भवति। अतः तस्य कृते काचित् वीआईपी सुविधा अस्ति अत्र। बहुवचनस्य यत् रूपं भवति द्वितीया बहुवचने, तत् किञ्चित् वीआईपी रूपम् अस्ति, विशिष्टं। तत्र सम्यक् अवधानं करोतु। राजानं राजानौ राज्ञः ज मिलित्वा ज्ञः। अहं राज्ञः इति उच्चारणं करोमि। भवन्तः यदि कोङ्कण प्रान्ततः सन्ति राज्ञः न राज्ञः इति उच्चारणं कर्तुं शक्नुवन्ति। अथवा यथा भवताम् उच्चारणमस्ति राज्ञः, यथा भवतां राज्ञः, यथा भवतां मातृभाषी उच्चारणमस्ति तथा अनुवर्तयितुं शक्नुवन्ति। उत्तरभारते राज्ञः गय राज्ञः इति वदन्ति। यथा भवताम् उच्चारणं सुकरम् अस्ति, किन्तु अक्षरं किमस्ति इति अवगच्छन्तु। राज्ञः ज ञ अः इति वयं वर्णमालायां पठितवन्तः। अतः अहं तथा उच्चारणं करोमि, किन्तु एतत् अनिवार्यं नास्ति, यतोहि अत्र उच्चारणविषये प्रान्तानुसारं भेदाः सन्ति। समीचीनं। वाक्यानि पठतु जयश्री महोदय। दूतः राजानं सूचयति। महाराजः राजानौ प्रस्तावं लेखयति। महाराजः राजानौ प्रस्तावं लेखयति। जनकः सीतायाः स्वयंवरे राज्ञः अभिनन्दति। जनकः अभिनन्दति। जनकः कान् अभिनन्दति? जनकः सीतायाः स्वयंवरे राज्ञः अभिनन्दति। सुन्दरं। मम प्रश्नः लघु अस्ति। राज्ञः अभिनन्दति।
जनकः कान् अभिनन्दति? जनकः राज्ञः अभिनन्दति। सुंदर। दूतः सूचयति। दूतः कं सूचयति? दूतः राजानं सूचयति। सूचयति। महाराजः संधि प्रस्तावं लेखयति। महाराजः कौ संधि प्रस्तावं लेखयति? महाराजः राजानौ सन्धिप्रस्तावं लेखयति। हाँ, प्रश्नं सम्यक् शृण्वन्तु। जनकः कान् अभिनन्दति? जनकः राज्ञः अभिनन्दति। हाँ, यदि प्रश्नः अस्ति जनकः सीतायाः स्वयंवरे कान् अभिनन्दति अथवा जनकः कुत्र राज्ञः अभिनन्दति अथवा जनकः कस्याः स्वयंवरे राज्ञः अभिनन्दति तर्हि पूर्णम् उत्तरम्। किन्तु जनकः कान् अभिनन्दति, कान् इत्युक्ते द्वितीया विभक्त्याः पदम् आवश्यकम्। सीतायाः स्वयंवरे इति कदाचित् न वदति तर्हि चलति, तत् विशेषणरूपेण अस्ति। जनकः कान् अभिनन्दति? जनकः राज्ञः। राज्ञः ज्ञः वदन्ति, ज्ञः वदन्ति, ज्ञः वदन्ति अथवा द न ज्ञः राज्ञः। तत् मातृभाषी उच्चारणं दृष्ट्वा अनुवर्तयन्तु, तथा अधुना विशिष्टं नास्ति, किन्तु लेखनसमये स्पष्टं। हाँ, अत्र आत्मन् शब्दः अस्ति तर्हि किं भवति? आत्मानम्, आत्मानौ, आत्मनः, आत्मनः। प्रथमा बहुवचने आत्मानः, द्वितीया बहुवचने आत्मनः। अग्रे वयम् अभ्यासं करिष्यामः। उपरि अपि एवमेव प्रश्नद्वारेण अपि वयं ज्ञानं सुदृढं कुर्मः। ग्रामीणः वदति, ग्रामीणः वदति, अत्र प्रश्नः कथं भविष्यति? प्रश्नः, उत्तरं न पृच्छामि। ग्रामीणः कं वदति? उत्तरं किं भविष्यति? ग्रामीणः मन्त्रिणं वदति। ग्रामीणः मन्त्रिणं वदति। द्विवचने प्रश्नः कथं भविष्यति? सुन्दरम्, उत्तमः प्रयत्नः। सभाध्यक्षः कौ सम्मानयति? सुन्दरं, बहु उत्तमम्। उत्तरं? सभाध्यक्षः मन्त्रिणौ सम्मानयति। हाँ, सर्वे अपि यदा उत्तरं वदन्ति, वाक्यं वदन्ति, ग्रामीणः मन्त्रं वदति, तर्हि प्रयत्नं कुर्वन्तु। मनसि प्रश्नः प्रथमम् आगच्छति। ग्रामीणः कं वदति इति प्रश्नः मनसि भवतु, अनन्तरं वाक्यं मुखेन पठन्तु। प्रश्नः मनसि किन्तु उत्तरं मुखेन उच्चैः वदतु। द्विवचनं, सभाध्यक्षः कौ सम्मानयति, प्रथमं मनसि प्रश्नः भवतु, अनन्तरम् उत्तरं वदन्तुम् उच्चैः। सभाध्यक्षः मन्त्रिणौ सम्मानयति। बहुवचने प्रश्नः कथं भविष्यति? कः वदति? प्रधानमन्त्री कान् सम्बोधयति? सुन्दरं, बहु। के सम्बोधयति अथवा कान् सम्बोधयति? कान् सम्बोधयति। कान्। किमर्थं के अथवा किमर्थं कान्? द्वितीया बहुवचन। द्वितीया बहुवचन। सम्यक् अस्ति। द्वितीया बहुवचन। कं, कौ, कान्, द्वितीया। समीचीनम्। अतः प्रश्नः कथं भवति इति अवगतवन्तः। अधुना अग्रे वयं यदा वाक्यानि पठामः तदा एवमेव प्रश्नः स्त्रीलिङ्गे अपि भवति। ऋषिः पवित्रां सरितम् अवगाहते। वाक्यं वयं पठामः तर्हि अवगाहते इति नूतनं पदम्। एतस्य अर्थं वयं कदाचित् न जानीमः, चिन्ता मास्तु, किन्तु पवित्रां सरितं पदं श्रुत्वा प्रश्नं वक्तुं शक्नुवन्ति वा? अर्थम् अहम् अनन्तरं वदामि अथवा न अपि वदामि, किन्तु प्रश्नस्य कृते अर्थबोधः न आवश्यकः। प्रश्नस्य कृते पवित्रां सरितं दृष्ट्वा प्रश्नं प्रष्टुं शक्नुवन्ति। कः पृच्छति अत्र प्रश्नं? ऋषिः काम् अवगाहते। सुन्दरं, काम् अवगाहते। चित्रं दृष्ट्वा वयं अवगन्तुं शक्नुमः। अवगाहते इत्युक्ते किम्? अनुमानं कर्तुं शक्नुमः। किन्तु
ऋषिः काम् अवगाहते। अत्र अधिकबोधस्य आवश्यकता नास्ति। तर्हि यदा अत्र वाक्यं कोऽपि पठति तदा वयं प्रथमं मनसि प्रश्नं पृच्छामः, किञ्चित् गेप् स्पेस् स्वीकुर्मः, चिन्ता नास्ति। वक्तुं किञ्चित् समयं स्वीकुर्मः, एकं वाक्यं मध्ये किञ्चित्, तेन अभ्यासः सम्यक् भविष्यति। अस्तु, स्त्रीलिङ्गे वाक्यानि कः पठति? अहं पठामि। आं, स्वागतम्। ऋषिः पवित्रां सरितम् अवगाहते। हा, तर्हि अत्र कथं पठतु? प्रथमं प्रश्नमपि वदतु, अनन्तरम् उत्तरं। तेन सर्वेषामपि श्रवणमपि तथैव भवतु, अभ्यासः अपि तथैव भवतु। अवगाहते अर्थात् डुबकी लगाना। अवगाहते इत्युक्ते डुबकी लगाना। स्पष्टः अर्थः? आम्। प्रश्नम् उत्तरं द्वयमपि वदतु। स्वागतम्। ऋषिः काम् अवगाहते? ऋषिः सरितम् अवगाहते। सुन्दरं। पवित्रां सरितमपि वदति, चिन्ता नास्ति। विशेषणमस्ति, अतः काम् इति द्वारा विशेषणमपि करोतु। अग्रे द्विवचने, चिन्ता नास्ति। भक्तः के अर्चति? भक्तः गंगा यमुने सरितौ अर्चति। सुन्दरं, बहु उत्तमम्। समीचीनं। सरितः कः भवन्ति? न, सरितः इति पदम् अपसारयतु, अत्र प्रश्नचिह्नं स्थापयतु, प्रश्नशब्दम्। सरितः उभयतः आश्रमः भवन्ति। सरितः काः उभयतः काः भवन्ति? श्वेता महोदया उक्तवती, वदतु श्वेता महोदया। काः उभयतः आश्रमाः भवन्ति। यदा प्रश्नं कुर्मः तर्हि स्थूलाक्षरेण लिखितं पदं दूरे कुर्मः, सरितः दूरे, तस्य स्थाने प्रश्नवाचक शब्द काः। अवनी महोदय। उभयतः आश्रमाः भवन्ति। सुन्दरम्। अवनी महोदय, प्रश्नं वदतु, उत्तरं वदतु। का आश्रमः सरितः? श्वेता महोदय, श्वेता महोदय, एकवारं पुनः वदतु। काः उभयतः आश्रमाः भवन्ति। अवनी महोदय। काः उभयतः आश्रमाः भवन्ति। सरितः उभयतः आश्रमाः भवन्ति। अत्र किञ्चित् सन्देहः अस्ति अथवा अस्पष्टता अस्ति। किमर्थम्? उभयतः इति नूतनः शब्दः, तस्य कः अर्थः इति न जानीमः, अतः अर्थे संकोचः अस्ति, अर्थ अवगमने संकोचः अस्ति। उभयत इत्युक्ते दक्षिणतः वामतः अथवा पुरतः पृष्ठतः, दोनों तरफ। नदी के 4 किनारे होते या 2 किनारे? 2। तो दोनों किनारे, दोनों और उभयतः, सरितः उभयतः। अत्र सरितं सरितौ सरितः द्वितीया अस्ति। उभयतः कृते का विभक्तिः भवति इति नियमः अग्रे आगच्छति, वयं तत्र पठिष्यामः। तो अत्र द्वितीया विभक्ति अस्ति, सरितः उभयतः। गंगा सरित, यमुना सरित, गोदावरी, कावेरी, गंडकी, एताः सर्वाः सरितः सन्ति। सरयू सरित, एताः सरितः उभयतः, सर्वाः सरितः उभयतः आश्रमाः भवन्ति। सरितः उभयतः आश्रमाः भवन्ति। काः उभयतः आश्रमाः भवन्ति? काः उभय रमेश महोदय। सरितः उभयतः आश्रमाः भवन्ति। सुन्दरं, बहु उत्तमम्। अस्तु, अग्रिमं वाक्यं पठतु। कः पठति?
शिल्पा अहं महोदय पठामि। अस्ति वा? रमेश महोदय स्वागतम् स्वागतम्। इन्द्रः का प्रेषयति? इन्द्रः कां प्रेषयति? इन्द्रः अप्सरसं प्रेषयति। सुन्दरं, बहु उत्तमं। द्विवचने इन्द्रः के अभिनन्दति? इन्द्रः अप्सरसौ अभिनन्दति। सम्यक्? समीचीनं, बहु सुन्दरं। कौ अभिनन्दति न के अभिनन्दति। अप्सरसौ स्त्रीलिङ्ग् द्विवचनमस्ति। इन्द्रः के अभिनन्दति, इन्द्रः अप्सरसौ अभिनन्दति। अप्सरस शब्दस्य द्विवचनम् अप्सरसौ। प्रश्नः का के काः, कां के काः। नदीं नद्यौ नदीः द्वितीया। कां के, नद्यौ शब्दः अस्ति किन्तु पुनरपि प्रश्नः के। समीचीनम्, अनुवर्तयतु अग्रे। इन्द्रः काः पश्यति? पश्यति। समीचीनम्। इन्द्रः अप्सरसः पश्यति। समीचीनं, बहु सुन्दरम्। इन्द्रः कां प्रेषयति, इन्द्रः के अभिनन्दति, इन्द्रः काः पश्यति। समीचीनम्। अग्रे नपुंसकलिङ्ग् वाक्यानि सन्ति। नपुंसकलिङ्ग् वाक्यानि सन्ति। अत्रापि एवमेव प्रश्नः भवति, एवमेव उत्तराणि। कः वदिष्यति स्त्रीलिङ्गे? अहं वदामि। अर्चना महोदय वदति वा? आम्, स्वागतम्। अर्चना महोदय वदतु। शिल्पा महोदय अग्रे अवसरं ददामि। चलति? सैनिकः महोदय सैनिकः किं धारयति? सैनिकः वर्म धारयति। सुन्दरम्। सैनिकौ के धारयतः? सैनिकौ वर्मणि धारयतः। सुन्दरं, बहु उत्तमम्। सैनिकाः कानि धारयन्ति? समीचीनं। सैनिकाः वर्माणि धारयन्ति। वर्माणि धारयन्ति। वर्मा मा दीर्घः। वर्माणि धारयन्ति। सुन्दरम्। अग्रे। मल्लः किं मल्लः किं दर्शयति? मल्लः वपुः दर्शयति। वपुः विसर्गः। मल्लः वपुः दर्शयति। सुन्दरम्। मल्लौ के दर्शयतः? सुन्दरम्। मल्लौ वपुषि दर्शयतः। वपुषी शी किञ्चित् अधिकः दीर्घः भवति, अभ्यासकालः अस्ति, तर्हि चलति, चिन्ता नास्ति। किन्तु अल्पः न भवतु। वपुषी न, वपुषी दर्शयतः। मल्लौ वपुषि दर्शयत। सुन्दरं, बहु उत्तमम्। अग्रे बहुवचने। मल्लाः कानि दर्शयन्ति? मल्लाः वपुंषि दर्शयन्ति। समीचीनं, सुन्दरं। पश्यन्तु, अधुना वयं द्वितीया विभक्तिं पठामः। तर्हि प्रश्नः अपि किं के कानि, अथवा पुल्लिङ्गे कं कौ कान् इति कुर्मः। अग्रे तृतीया विभक्तिं पठिष्यामः, चतुर्थी पञ्चमी। तदापि यदा या विभक्ति प्रारम्भे भवति, यस्याः विभक्त्याः प्रारम्भः भवति, तस्याः विभक्त्याः किं शब्दस्य रूपाणि आवश्यकानि भवन्ति प्रश्ननिमित्तं। तृतीयां पठिष्यामः, तर्हि केन काभ्यां कैः। पुल्लिङ्गे नपुंसकलिङ्गे अपि केन काभ्यां कैः। स्त्रीलिङ्गे कया काभ्यां
काभिः। एवं तानि रूपाणि अपि स्मृत्वा वयम् उपविशामः, तेन प्रश्नकाले सुविधा भविष्यति। अतः किं शब्दस्य एकवारं शब्दरूपाणां पुनरावर्तनं कुर्वन्तु। स्मरणे अस्ति एव, गतवर्षे वयं पठितवन्तः, किन्तु तस्य अत्र प्रयोगः भविष्यति। सम्पूर्णरूपाणि स्मरणे न सन्ति तदपि यां विभक्तिं पठामः तस्याः विभक्त्याः रूपाणि तु स्मरणे भवतु। अस्तु, अग्रिमानि वाक्यानि पठतु शिल्पा महोदय। अत्रापि प्रश्नः आवश्यकः अस्ति, किन्तु प्रथमं पृष्ठसङ्ख्या, महोदय। पाठ्यबिन्दु तथा सूचना। स्वागतम्। पृष्ठसङ्ख्या का, पाठ्यबिन्दुः कः तथा सूचनां पठतु। पृष्ठसङ्ख्या 98। पृष्ठसङ्ख्या हलन्त पाठ्यबिन्दु हलन्त शब्दानां सुन्दरं। द्वितीया प्रयोगः। कं छात्रम् इच्छति? प्रश्नः अत्रापि प्रश्नः भवति। प्रथमं प्रश्नः, शिक्षकः कं छात्रम् इच्छति? शिक्षकः बुद्धिमन्तं छात्रम् इच्छति। प्रश्नः शिक्षकः बुद्धिमन्तं छात्रम् इच्छति। अत्र बुद्धिमन्तं विशेषणरूपेण अस्ति। तर्हि प्रश्नः भवति, महोदय, शिक्षकः कं छात्रम् इच्छति? शिल्पा महोदय वदतु। सुन्दरम्। अधुना उत्तरं वदतु। महोदय, प्रथमं प्रश्नः, मम ध्वनिः आगच्छति शिल्पा महोदय? महोदय, आम शिल्पा महोदय, मेरी आवाज सुन पा रहे शिल्पा महोदय? ध्वनिः सम्यक् अस्ति आचार्य। कं छात्रम् इच्छति? शिक्षात्रम् इच्छति। शिक्षकः एक बार म्यूट करो शिल्पा महोदय, एक बार म्यूट करो। म्यूट भवती, म्यूट करोमि एकवारं। ध्वनिः बहु पुरतः पृष्ठतः भवति। अहं वदामि तस्य बहु अनन्तरं भवत्याः ध्वनिः आगच्छति। कदाचित् नेट्वर्क् समस्या कारणेन अस्ति। शिक्षकः कं छात्रम् इच्छति? शिक्षकः बुद्धिमन्तं छात्रम् इच्छति। द्विवचने अपि प्रथमं प्रश्नः, शिक्षकः कौ छात्रौ इच्छति? शिक्षकः बुद्धिमन्तौ छात्रौ इच्छति। एकवचनं द्विवचनं सामान्यम् अस्ति। अत्र विशेष अवधानस्य बहु आवश्यकता नास्ति, किन्तु द्वितीया विभक्त्याः बहुवचनं हलन्त शब्देषु सावधानी आवश्यकी अस्ति। द्वितीया बहुवचने, अजन्त शब्देषु अपि तथैव आसीत् खलु। एकवचनं द्विवचनं सामान्यम् अस्ति, बहुवचनं यदस्ति तत्र विशिष्टम् अवधानम् आवश्यकम्। शिक्षकः कान् छात्रान् इच्छति? शिक्षकः बुद्धिमतः, बुद्धिमन्तं, बुद्धिमन्तौ, बुद्धिमतः। द्वितीया बहुवचनं बुद्धिमतः किं भवति? बुद्धिमतः। शिक्षकः कान् छात्रान् इच्छति? शिक्षकः बुद्धिमतः छात्रान् इच्छति। शिक्षकः बुद्धिमतः छात्रान् इच्छति। शिल्पा महोदय पुनः पठतु अधुना। कदाचित् नेट्वर्क् समस्या आसीत्, ध्वनिः बहु विलम्बेन आगच्छति स्म।
पुनः प्रयत्नं करोति। अस्तु, अन्यः कः प्रयत्नं करोति? शुचि भवती पठति वा? शिल्पा महोदय एकदा पुनः जॉइन करोतु, कदाचित् नेटवर्क समस्या अस्ति इति अनुभवामि भवत्याः तत्र। अपर्णा महोदय भवती पठति वा? आम् आम् आचार्य। स्वागतम्। त्वं कं जनम् अनुसर? त्वं महान्तं जनम् अनुसर। त्वं कौ जनौ अनुसर? त्वं महान्तौ जनौ अनुसर। त्वं कान् जनान् अनुसर? त्वं महतः जनान् अनुसर। सुन्दरं, बहु उत्तमम्। अग्रे अपि पठतु। जनाः कं वदन्ति? जनाः मन्त्रिणं वदन्ति। जनाः कौ वदन्ति? जनाः मन्त्रिणौ वदन्ति। समीचीनं, सुन्दरं। जनाः कान् वदन्ति? जनाः मन्त्रिणः वदन्ति। सभासदः कं पश्यन्ति? सभासदः राजानं पश्यन्ति। सभासदः कौ पश्यन्ति? सभासदः राजानौ पश्यन्ति। सभासदः कान् पश्यन्ति? सभासदः राज्ञः पश्यन्ति। समीचीनं, सुन्दरं, बहु उत्तमं। शिल्पा महोदय तदानीं नेटवर्क समस्या आसीत् प्रायः, अधुना पुनः आगतवती। पठतु एकवारम् अग्रे। स्त्रीलिङ्गशब्दः। जनाः कां तरन्ति? जनाः सरितं तरन्ति। जनाः के तरन्ति? जनाः सरितौ तरन्ति। जनाः काः तरन्ति? जनाः सरितः तरन्ति। सुन्दरं, बहु उत्तमम्। एवमेव अत्र एकमेव वाक्यम् अस्ति, प्रायः स्त्रीलिङ्गे हलन्त शब्देषु न्यूनाः शब्दाः सन्ति, अतः अत्र एकं शब्दं स्वीकृतं, सरितं, सरितौ, सरितः। इतोपि इकारान्ते क्षम्यतां, हलन्त शब्देषु स्त्रीलिङ्ग शब्दाः सन्ति। स्मरन्ति वा के शब्दाः सन्ति? चकारान्त स्त्रीलिङ्ग शब्दः कोऽपि अस्ति वा? वाक् प्रातिपदं वाक् वाचौ वाचः। द्वितीया विभक्तिः वाचं वाचौ वाचः। तर्हि वाक्यं वाच शब्दस्य द्वितीया विभक्त्यां वाक्यं सम्भवति वा? भवति वा? भवान् मधुरां वाचं वदतु, अथवा अहं मधुरां वाचं वदामि, अथवा सर्वे मधुरां वाचं वदन्तु, अहं मधुरां वाचं शृणोमि। सम्भवति वा? सर्वे कां वाचं वदन्ति? सर्वे मधुरां वाचं वदन्ति। द्विवचने कथं भविष्यति एतस्य परिवर्तनं? प्रश्नः उत्तरं च। सर्वे के वाचे, एवं वाचं वाचौ वाचः, के वाचे, सत्यं? वाचौ।
सर्वे के वाचौ वदन्ति सर्वे मधुरे वाचौ वदन्ति सर्वे कान् प्रश्नः किं भविष्यति वाच् शब्दस्य बहुवचनं वाचः हाँ हाँ सर्वे कां मधुरां वदन्ति सर्वे मधुरां वाचं वदन्ति अथवा कां वदन्ति सर्वे कां वदन्ति सर्वे मधुरां वाचं वदन्ति सर्वे के वदन्ति सर्वे मधुरे वाचौ वदन्ति सर्वे काः वदन्ति सर्वे मधुराः वाचः वदन्ति इतोपि हलन्त स्त्रीलिंग शब्दः कोऽपि परिषद आचार्य परिषद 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 शब्दस्य वाक्यनिर्माणं सम्भवति वा परिषद इत्युक्ते किम् दिल्लीनगरे परिषद् भवति हाँ प्रथमा विभक्ति परिषद भवति परिषद अस्ति प्रथमा विभक्ति अत्र द्वितीया विभक्ति पाठ्यबिन्दुः अहं परिषदं गच्छामि सुन्दरम् अहं परिषदं मन्त्रिणः परिषदं स्वीकरोति हाँ स्वीकुर्वन्ति सुन्दरम् स्वीकरोति वस्तुतः स्वीकरोति इति प्रयोगः तत्र भवति यत्र व्यवहारः भवति किन्तु अस्माकम् अनुवाददृष्ट्या अधुना चालयामः वाक्य अभ्यासनिमित्तं चलति परिषदं सञ्चालयति इति कुर्मः तर्हि व्यावहारिकं भवति सभा चलाना सञ्चालन करना मन्त्रिणः परिषदं सञ्चालयन्ति समीचीनम् अहं परिषदं प्रविशामि अहं परिषदं पश्यामि एवमेव द्विवचने बहुवचने च वाक्यानि भवन्ति अस्तु अग्रे शिल्पा महोदया भवती एव पठतु नपुंसकलिंग शब्दानां वाक्यानि विशेष्य विशेषण स्थाने किम इति शब्दमेव स्थापयतु एकमेव शब्दं प्रश्नद्वयं मास्तु सः किं मन्दिरं निर्माति सः किं निर्माति इति सः किं निर्माति सः बृहत् मन्दिरं निर्माति सः के निर्माति सः बृहति मन्दिरे निर्माति सः कानि निर्माति सः बृहति मन्दिराणि निर्माति सुन्दरम् भवान् किम् उच्चारयतु भवान् नाम उच्चारयतु सुन्दरम् भवान् के उच्चारयतु भवान् नामनि उच्चारयतु समीचीनम् भवान् कानि उच्चारयतु भवान् नामानि उच्चारयतु सुन्दरम् अहं प्रथमवाक्ये उक्तवान् अत्र किं शब्दद्वारा प्रश्नं करोतु सरलतार्थं प्रारम्भे एव जटिलता न भवतु एतदर्थं किं के कानि नहीं तो कन्फ्यूजन कदाचित् सम्भवति अतः यदि सम्यक् स्मरणम् अस्ति तर्हि सः मन्दिरं निर्माति सः बृहत् मन्दिरं निर्माति बृहत् इति विशेषणमस्ति तर्हि प्रश्नः भवति कीदृशं कैसा सः कीदृशं मन्दिरं निर्माति सः कीदृशे मन्दिरे निर्माति सः कीदृशानि मन्दिराणि निर्माति एवमपि प्रश्नः सम्भवति कीदृश शब्दः अस्ति शकारान्त अपि अस्ति अपि च अत्र अहं चैट बॉक्स मध्ये लिखामि भवतां बोधः भवतु एतदर्थं चैट बॉक्स मध्ये लिखामि अस्माकम् उद्देश्यं शब्दानां भारः भवतु इति नास्ति अतः कीदृश इति शब्दः अस्ति पुल्लिंग स्त्रीलिंग नपुंसकलिंगे अत्र नपुंसकलिंगे एव लिखामि कीदृशं कीदृशे कीदृशानि भवतां सरलतया अभ्यासः भवतु एतदर्थं
एतत् उपयोगं कर्तुं शक्नुमः। एवमेव कीदृश शब्दः शकारान्तः अपि अस्ति। कदाचित् भवतां मनसि अग्रे प्रश्नः आगच्छेत्, अधुना नास्ति। कीदृश इति प्रातिपदिकम् अस्ति, तर्हि तस्य रूपाणि भवन्ति अग्रे यदा वयं दिक् शब्दस्य रूपाणि दृष्टवन्तः तथैव एतस्यापि रूपाणि भवति। कीदृक्, कीदृशौ, कीदृशः। केवलं भवतां ध्याने भवतु, अतः वदामि, अभ्यासार्थं न वदामि। अधुना वयम् एतस्य अभ्यासं न कुर्मः। अग्रे यदा शकारान्तस्य सम्यक् अभ्यासः भवति, क्षम्यतां, कीदृक्, कीदृशौ, कीदृशः पुल्लिङ्गे अस्ति। अत्र नपुंसकलिङ्गे किञ्चित् भिन्नं भवति। दीर्घऋकारः अनुस्वारः। द्विवचने कीदृशी। उपरि लिखितं कीदृक्, कीदृशौ, कीदृशः पुल्लिङ्गे। कीदृक्, कीदृशी, कीदृशी स्त्रीलिङ्गे, नपुंसकलिङ्गे। स्त्रीलिङ्गे तु समानमेव अस्ति। नपुंसक स्त्रीलिङ्गे एकमेव रूपं भवति। कीदृशी, कीदृश्यौ, कीदृश्यः। एवम्। अतः अत्र विशिष्टम् अवधानं मास्तु। अस्माकम् अवधानं कुत्र भवतु? पाठ्यबिन्दुमध्ये। अतः कीदृशं, कीदृशे, कीदृशानि इति प्रश्नं कृत्वा एव अहम् अग्रे सरितवान्। अस्तु, अग्रे रूप अभ्यासः अस्ति हलन्तशब्दानां। सुषमा महोदया, भवती पठति वा? अहं स्क्रीन दर्शयामि। सुषमा महोदया। आचार्य, मोबाइल की बैटरी बहुत कम है, मैं स्किप सुन पाऊंगी आज। उन्नति महोदया, भवती पठति वा? महोदय, स्वागतम्। पृष्ठसङ्ख्या 99 पाठ्यबिन्दु हलन्तशब्दानां द्वितीयारूपाणि अधो निर्दिष्टानि रूपाणि स्मरत। पुल्लिङ्गे जकारान्त प्रातिपदिकं वणिज्, एकवचनं वणिजं, द्विवचनं वणिजौ, बहुवचनं वणिजः। सुन्दरम्। तकारान्तः मरुत्, एकवचने मरुतं, मरुतौ, मरुतः। अग्रे पठामि? आमां, पठतु। तकारान्तः पचत् प्रातिपदिकम्, एकवचने पचन्तं, पचन्तौ, पचतः। तकारान्तः धीमत् प्रातिपदिकं, धीमन्तं, धीमन्तौ, धीमतः। सुन्दरम्। तकारान्तः महत् प्रातिपदिकम्, एकवचने महान्तं, महान्तौ, महतः। नकारान्तः मन्त्रिन् प्रातिपदिकम्, एकवचने मन्त्रिणं, मन्त्रिणौ, मन्त्रिणः। नकारान्तः आत्मन् प्रातिपदिकम्, आत्मानं, आत्मानौ, आत्मनः। नकारान्तः राजन् प्रातिपदिकं, राजानं, राजानौ, राज्ञः। सुन्दरं, बहु उत्तमं। पश्यन्तु, अत्र कानिचित् रूपाणि सन्ति। अत्र उच्चारणसमये अवधानम् आवश्यकं। विशेषरूपेण कुत्र? द्वितीयायाः बहुवचने भेदः भवति, सः भेदः द्वितीयायाः बहुवचने। अहम् अत्र पर्यन्तमेव प्रथमम् अभ्यासं कारयामि।
अहं वदामि भवन्तः अनुवदन्तु। उन्नति महोदय भवती एव माइक अनम्यूट कृत्वा वदतु, अन्ये सर्वे म्यूट कृत्वा। महोदय सम्यक् न श्रूयते। ध्वनिः नास्ति आचार्य। अधुनापि नास्ति ध्वनिः? मन्दम् आगच्छति। अस्तु पुनः जॉइन करोतु। दूरतः आगच्छति। ध्वनिः दूरतः आगच्छति आचार्य। स्पष्टं नास्ति। अहं पुनः जॉइन करोमि पुनः। अधुना मम ध्वनिः स्पष्टः अस्ति वा? न महोदय। न महोदय। हरि ओम्। अधुना? आम् आम् इदानीं अधुना श्रूयते। अधुना पश्यन्तु। अधुना न, अधुना नास्ति। इत्युक्ते अधुना सम्यक् अस्ति। आम् अधुना सम्यक्। अस्तु। अहम् एकवारं प्रथमा विभक्तिं तथा द्वितीया विभक्तिं विभक्तिद्वयमपि वाचयामि। भवन्तः अनुवदन्तु। उन्नति महोदय अनम्यूट कृत्वा वदतु, अन्ये सर्वे यथा पूर्वं म्यूट कृत्वा। जकारान्त पुल्लिंग शब्दः वणिज् प्रातिपदिकम्। जकारान्त पुल्लिंग शब्दः वणिज् प्रातिपदिकम्। वणिक् वणिजौ वणिजः प्रथमा। वणिक् वणिजौ वणिजः प्रथमा। वणिजं वणिजौ वणिजः द्वितीया। वणिजं वणिजौ वणिजः द्वितीया। अधुना साक्षात् नकारान्तं प्रति नयामि, अनन्तरं तकारान्तं वदामः। नकारान्तः पुल्लिङ्गः मन्त्रिन् प्रातिपदिकम्। नकारान्तः पुल्लिङ्ग मन्त्रिन् प्रातिपदिकम्। नकारान्त पुल्लिङ्ग मन्त्रिन् प्रातिपदिकम्। नकारान्तः पुल्लिङ्ग मन्त्रिन् प्रातिपदिकम्। मन्त्री मन्त्रिणौ मन्त्रिणः प्रथमा। मन्त्री मन्त्रिणौ मन्त्रिणः प्रथमा। मन्त्रिणं मन्त्रिणौ मन्त्रिणः द्वितीया। मन्त्रिणं मन्त्रिणौ मन्त्रिणः द्वितीया। सुन्दरम्। नकारान्त पुल्लिङ्ग आत्मन् प्रातिपदिकम्। नकारान्तः पुल्लिङ्गः आत्मन् प्रातिपदिकम्। नकारान्त विसर्गः नास्ति, वस्तुतः नकारान्त वक्तव्यं, किन्तु नकारान्त समास कृत्वा वदामः चेत् नकारान्त पुल्लिङ्ग नकारान्त पुल्लिङ्ग आत्मन् प्रातिपदिकम्। आत्मा आत्मानौ आत्मानः प्रथमा। आत्मा आत्मानौ आत्मानः प्रथमा। आत्मानः प्रथमा। आत्मानः प्रथमा। आत्मा आत्मानौ आत्मानः प्रथमा। आत्मा आत्मानौ आत्मानः प्रथमा। सुन्दरम्। आत्मानम् आत्मानौ आत्मनः द्वितीया। आत्मानम् आत्मानौ आत्मनः द्वितीया। सुन्दरम्। आत्मा आत्मानौ आत्मानः प्रथमा। आत्मानम्
आत्मानौ आत्मनः द्वितीया। अवगतम? स्पष्टम? आत्मानः प्रथमा बहुवचनम, आत्मनः द्वितीया बहुवचनम। अस्तु। नकारान्तेषु एकः अपवाद शब्दः अस्ति VIP। राजा इति शब्दः वयं शृणुमः। राजा VIP भवति व्यवहारकाले अपि। तर्हि अत्र अपि तस्य कृते विशिष्टं रूपं। नकारान्त पुल्लिङ्ग राजन् प्रातिपदिकम्। नकारान्त पुल्लिङ्ग राजन् प्रातिपदिकम्। राजा राजानौ राजानः प्रथमा। राजा राजानौ राजानः प्रथमा। राजानं राजानौ राज्ञः द्वितीया। राजानं राजानौ राज्ञः द्वितीया। सुन्दरम्। अग्रे अस्ति तकारान्त शब्दः। अत्र चत्वारः भेदाः सन्ति, अहं बोधितवान् आसम्। प्रथमः सरलः भेदः अस्ति यत्र किमपि परिवर्तनं नास्ति, सर्वथा समानम्। तादृशं शब्दं स्वीकुर्मः। मरुत्। तकारान्तः पुल्लिङ्गः मरुत् शब्दः। तकारान्तः पुल्लिङ्ग शब्दः मरुत्। मरुत् शब्दः अथवा तकारान्त पुल्लिङ्ग मरुत् प्रातिपदिकम्। तकारान्त पुल्लिङ्ग मरुत् प्रातिपदिकम्। मरुत् मरुतौ मरुतः प्रथमा। मरुत् मरुतौ मरुतः प्रथमा। मरुतं मरुतौ मरुतः द्वितीया। मरुतं मरुतौ मरुतः द्वितीया। सुन्दर। अत्र किमपि परिवर्तनं नास्ति, सर्वथा सामान्यं। किन्तु एतादृशाः शब्दाः न्यूनाः सन्ति। मरुत् भूभृत् द्वित्राः शब्दाः एव आगच्छन्ति। महीभृत्। अस्तु। अग्रे अस्ति शत्रुप्रत्ययान्त शब्दः। खादन् पिबन् लिखन् खाते हुए। क्रियापदतः निर्मितः शब्दः। पचति पचत्, लिखति लिखत्, हसति हसत्, गच्छति गच्छत्। अत्र विशिष्टानि क्रियापदानि सन्ति। जानाति गृह्णाति। एतेषाम् अधुना अभ्यासं न कुर्मः, तत्र किञ्चित् परिवर्तनं भवति। किन्तु सामान्यरूपेण यानि अति अतः अन्ति युक्तानि पदानि सन्ति, पठति पठतः पठन्ति, लिखति लिखतः लिखन्ति, तेषां सर्वेषामपि समानं रूपं भवति। तर्हि तकारान्त पुल्लिङ्ग पचत् प्रातिपदिकम्। तकारान्त पुल्लिङ्ग पचत् प्रातिपदिकम्। पचन् पचन्तौ पचन्तः प्रथमा। पचन् पचन्तौ पचन्तः प्रथमा। पचन्तं पचन्तौ पचतः द्वितीया। पचन्तं पचन्तौ पचतः द्वितीया। पश्यन्तु, अन्यानि त्रीणि रूपाणि सन्ति। ये 3 प्रकार के जो रूप आएंगे उसमें न बीच में जुड़ता है। शब्द तकारान्तः अस्ति, शब्दः तकारान्त प्रातिपदिकम्। किन्तु प्रथमा एकवचने, द्विवचने, बहुवचने, द्वितीयायाः एकवचने तथा द्विवचने। 5 स्थानेषु प्रारंभ के जो 5 रूप है, 21 में से शुरू के 5, वहां पर बीच में न आता है। शत्रु प्रत्ययान्त अस्ति तर्हि केवलं नकारः मध्ये आगच्छति। पचत है तो बीच में न आ जाएगा, पचन। ठीक है। और एक वचन में वो त हट जाता है, बाकी सब में वो त बना रहता है। पचन पचन्तौ, न भी है और तौ भी है। यथा मरुतौ, किंतु यहाँ पचतौ नहीं है, पचन्तौ, बीच में न जुड़ गया। मरुतः मरुतौ, तो यहाँ बनता है पचन्तः, पचतः नहीं है, पचन्तः। मरुतम पचतम नहीं है, पचन्तम। मरुतौ पचन्तौ। ये केवल 5 जगह है, आगे जाकर के सब इसी लाइन में आ जाते हैं। पचतः, और यहां से लेके तृतीया, चतुर्थी, पंचमी सब समान है। ये भेद जो है शुरू के 5 के लिए है।
थोड़ी सी जो तपस्या है आपको स्मरण में ध्यान में रखने की, वो शुरू के 5 में है, आगे जाकर के सब सरल हो जाएंगे। ठीक है। गच्छन्, गच्छन्तौ, गच्छन्तः, गच्छन्तं, गच्छन्तौ, अग्रे गत्वा गच्छतः, लिखन्, लिखन्तौ, लिखन्तः प्रथमा, लिखन्तं, लिखन्तौ, लिखतः द्वितीया। अर्चना करके कोई ज्वाइन होना चाहता है, अर्चना। हाँ, वो आ रहे हैं रिक्वेस्ट, लेकिन एक्सेप्ट कर रहा हूँ, लेकिन यहाँ जोड़ नहीं पा रहे थे। हाँ, ओके। अभी महोदय, बहुवचने भेदः अस्ति द्वितीया। द्वितीया बहुवचने भेदः भवति। गच्छन्तं, गच्छन्तौ, गच्छतः, लिखन्तं, लिखन्तौ, लिखतः, हसन्तं, हसन्तौ, हसतः। तो जो प्रथमा का बहुवचन हमने सुना था, उससे द्वितीया का बहुवचन थोड़ा सा इसको ध्यान में रखना है। तो ये है शत्रु प्रत्यान, इसमें केवल न बीच में जुड़ता है, एतावत् परिवर्तनम्। अग्रे तृतीयं प्रातिपदिकं स्वीकुर्मः, महत्, क्षम्यतां, धीमत्। धीमत् तकारान्त पुल्लिंग धीमत् शब्दः। धीमत्, धनवत्, बलवत्, बुद्धिमत्, शक्तिमत्। वाला अर्थ वाले, बुद्धि वाला, धन वाला, बल वाला, शक्ति वाला। वाला अर्थे यानि प्रातिपदिकानि सन्ति तानि सर्वाणि अत्र आगच्छन्ति। एकं पश्यामः वयं, धीमत्, तकारान्त पुल्लिंग धीमत् प्रातिपदिकम्। तकारान्त पुल्लिंग धीमत् प्रातिपदिकम्। प्रथमा विभक्तिः, धीमान्, धीमन्तौ, धीमन्तः प्रथमा। धीमान्, धीमन्तौ, धीमन्तः प्रथमा। धीमन्तं, धीमन्तौ, धीमतः, धीमतः द्वितीया। धीमन्तं, धीमन्तौ, धीमतः द्वितीया। सुंदर। बुद्धिमान शब्द अस्ति तर्हि बुद्धिमान, बुद्धिमन्तौ, बुद्धिमन्तः प्रथमा। बुद्धिमान्, बुद्धिमन्तौ, बुद्धिमन्तः प्रथमा। बुद्धिमन्तं, बुद्धिमन्तौ, बुद्धिमतः द्वितीया। बुद्धिमन्तं, बुद्धिमन्तौ, बुद्धिमतः द्वितीया। सुंदर। एवमेव शक्तिमान, बलवान, मान अथवा वान अन्ते। एवमेव तवतु प्रत्यय, गतवान, खादितवान, पठितवान, लिखितवान। अत्र तथा उपरि पचन शब्द। अत्र कः भेदः? प्रथमा एक वचने नकार से पहले आ हो जाता है। पचन में अन है, बुद्धिमान में आन। गतवान आन। तो पचन, पचन्तौ, पचन्तः प्रथमा एक वचन में, अन, अन्तौ, अन्तः। केवलम अत्र भेदः अस्ति, अन, अन्तौ, अन्तः। बुद्धिमान अथवा गतवान मध्ये आन, अन्तौ, अन्तः। पीछे हम सीख के आए हैं ना। द्वितीया विभक्ति समान अस्ति। द्वितीया विभक्ति मध्ये पचन्तं, धीमन्तं, पचन्तौ, धीमन्तौ, पचतः, धीमतः। वो भेद यहाँ पर नहीं है। वो जो भेद था यहाँ तक, केवल एक महत् शब्द अस्ति, अत्र भेदः अग्रे अपि आगच्छति। गतवान्, धीमान्, धीमान्, गतवान्, धीमन्तौ, गतवन्तौ, धीमन्तः, गतवन्तः, धीमन्तं, गतवन्तं, धीमतौ, गतवन्तौ, धीमतः, गतवतः, गतवतः। एवमेव भवान शब्द अस्ति। भवान, भवन्तौ, भवन्तः, भवन्तं, भवन्तौ, भवतः। ये जो तीसरा प्रकार हमने सीखा धीमत वाला, उसमें 3 तरह के शब्द आएंगे।
बुद्धिमान, बलवान, शक्तिमान, इस तरह के मान अथवा वान अर्थात वाला अर्थ वाले, बुद्धि वाला, बल वाला, एक वो शब्द। दूसरे गतवान, पठितवान, लिखितवान, क्रियापदों के जो तवतु शब्द है भूतकाल के। और तीसरा है भवत प्रातिपदिकम सर्वनाम। ये तीनों का एक समान रूप चलेंगे। अग्रे चतुर्थः प्रकार अस्ति महत्। तकारांत पुल्लिंग महत् प्रातिपदिकम। तकारांत पुल्लिंग महत् प्रातिपदिकम। एतस्य अवधानं द्वितीया विभक्ति पंचरूप पर्यन्तम आवश्यकम। महान, महान्तौ, महान्तः प्रथमा। महान, महान्तौ, महान्तः प्रथमा। महान्तं, महान्तौ, महतः द्वितीया। महान्तं, महान्तौ, महतः द्वितीया। पुनः एक बार, महान, महान्तौ, महान्तः प्रथमा। महान, महान्तौ, महान्तः प्रथमा। महान्तं, महान्तौ, महतः द्वितीया। महान्तं, महान्तौ, महतः द्वितीया। हाँ, इसके लिए आप ऐसा ध्यान याद रखने के लिए, वस्तुतः एतत् लॉजिक नास्ति, किंतु भवतां स्मरणे भवतु, अतः एतत् लॉजिक वदामि। हाँ, महान इत्युक्ते वीआईपी, बड़े लोग वीआईपी होते ना, अतः तस्य कृते अपि वीआईपी सुविधा। राजा वीआईपी अस्ति महान, वस्तुतः महान जनः सरलः भवति, किंतु स्मरणे भवतु, अतः वदामि। सः विशिष्टः भवति, अतः तस्य कृते विशिष्टः नियमः। धीमान, धीमन्तौ, महान, महान्तौ, महन्तौ न, महान्तौ। एषः आन्, आन्तौ, आन्तः प्रथमा, आन्तम्, आन्तौ, अत्र पर्यन्तं भेदः चलति। अग्रे गत्वा सर्वेपि समानाः। अस्तु, पुल्लिंग शब्दानाम् एतानि रूपाणि सन्ति। एतानि यदि वयं सम्यक् अभ्यासं कुर्मः, स्मरामः, तर्हि अग्रे कठिनता न भवति। यदि भवन्तः एतानि रूपाणि पठितवन्तः, तर्हि स्त्रीलिङ्गे किमपि कष्टं नास्ति। मरुत् शब्दस्य यथा रूपम् अस्ति तथैव सरित् शब्दस्य रूपम्। शुद्ध शब्दस्य अपि तथैव रूपम्। अम्, अतौ, अतः इति योजनीयम्। अत्र एतेषु कुत्रापि भेदः नास्ति। तकारान्त स्त्रीलिङ्ग शब्दः सरित्। अधुना कः वदति मया सह? अर्चना महोदया वदति वा? अस्तु, वदति। आम् महोदय, नकारान्त, नकारान्तः पुल्लिङ्ग शब्द न, अत्र अग्रे स्त्रीलिङ्ग, तदहं पूर्वं ताडितवान् अस्मि। स्त्रीलिङ्ग शब्द, तकारान्त स्त्रीलिङ्ग सरित् शब्दः अथवा सरित् प्रातिपदिकं, ततः पठतु, भवती एव पठतु। तकारान्तः स्त्रीलिङ्ग, स्त्रीलिङ्ग सरित् शब्द। सरितं, सरितौ, सरितः द्वितीया। द्वितीया। धकारान्त शुद्ध शब्द, शुद्धं, शुद्धौ, शुद्धः द्वितीया। सुंदर। शकारान्त प्रावृष शब्द, प्रावृष शब्द। सुंदर। प्रावृषं, प्रावृषौ, प्रावृषः द्वितीया। समीचीनम्। शकारान्त आशीष शब्द, आशीषं, आशीषौ, आशीषः द्वितीया। सुंदरम, बहु उत्तमम्। अधुना अहं प्रथमा विभक्तिं तथा द्वितीयां वाचयामि, बुलवाता हूं। भवती अनुवदतु। अहं वदामि, भवती अनुवदतु। तकारान्त स्त्रीलिंग सरित् प्रातिपदिकम्।
अर्चना महोदय। मैं आम बोलवा भवती अनुवदतु, आप बोलिए पीछे। महोदय। तकारांत स्त्रीलिंग सरित प्रातिपदिकम। तकारांत सरित पदिकम। प्रातिपदिकम। सरित सरितौ सरितः प्रथमा। सरित सरितौ सरित प्रथमा। सरितम सरितौ सरितः द्वितीया। सरितम सरितौ सरितः द्वितीया। त थ द दकारांत शब्द अपि अस्ति, अहं दकारांत शब्दं मध्ये योजयामि। दकारांत स्त्रीलिंग शरद शब्दः। दकारांत स्त्रीलिंगी शरद सरल शब्द। शरत, हाँ, एक वचने द अस्ति, उसको त लिखा जाएगा। शरत, केवल एक जगह परिवर्तन। शरत शरद शरदौ शरदः प्रथमा। शरद शरदौ शरदः प्रथमा। शरदम शरदौ शरदः द्वितीया। शरदम शरदौ शरदः द्वितीया। शब्द तकारांत है या दकारांत? यदि दकारांत है तो प्रथमा के एक वचन में त लिखा जाएगा, केवल एक जगह परिवर्तन त। बाकी सब जगह शरदौ शरदः शरदम शरदौ शरदः, किमपि परिवर्तनं नास्ति, सरलम। त थ द ध धकारांत शब्द अस्ति क्षुद् समिद। क्षुद् इत्युक्ते बुभुक्षा क्षुधा, समिद इत्युक्ते समिधा। हवन भवति, यज्ञः भवति, तस्य ईंधनम अथवा काष्ठम, हवन में उपयोग होने वाली समिधा। तो धकारांत स्त्रीलिंग क्षुद् प्रातिपदिकम। धकारांत स्त्रीलिंगे शुद्ध प्रातिपदिकम। अत्रापि परिवर्तनम प्रथमा एक वचने ध अस्ति, उसको त बोलना है, त। क्षुत् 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 क्षुधौ क्षुधः प्रथमा। शुद्ध शुद्धौ शुद्धः प्रथमा। क्षुधम क्षुधौ क्षुधः द्वितीया। शुद्धम शुद्धौ शुद्धः द्वितीया। सुंदर। शकारांत शब्द अस्ति एषः विशिष्ट शब्द, वीआईपी। प्रावृष, प्रावृष इत्युक्ते वर्षा, बारिश। आजकल बारिश के भी नखरे बहुत हो गए ना, किसी वीआईपी से कम है क्या? नहीं। हाँ, अतः नियम एतस्य कृते वीआईपी, किंतु कुत्र पर्यन्तं? वन टाइम। प्रावृट एक वचने, केवलम एक वचने। शकारांत स्त्रीलिंग प्रावृष प्रातिपदिक। शकारांत स्त्रीलिंगे प्रावृष प्रतिपदिकम। हाँ, प्रावृष का अर्थ याद रखने के लिए प्रा को हटा दीजिए, क्या बच गया? वृष। वृष मतलब वर्षति, प्रा मतलब अधिक। प्रावृष जो बरसता है उसको प्रावृष बोलते हैं, वृष। प्रावृष वर्षति, वृष वर्ष, प्रावृष। अत्र एक वचने प्रावृट, श अस्ति तस्य स्थाने ट, टकारः, प्रावृट। किमुच्चारणं? प्रावृट। प्रथमा एक वचने, वन टाइम स्कीम। प्रावृट। अग्रे समानं प्रावृषौ प्रावृष। अहं वाचयामि। प्रावृट प्रावृषौ प्रावृषः प्रथमा। प्रावृट प्रावृषौ प्रावृषः प्रथमा। प्रावृषं प्रावृषौ प्रावृषः द्वितीया। प्रावृषं प्रावृषौ प्रावृषः द्वितीया। सुंदरम। एवमेव शकारांत एक इतोपि शब्द अस्ति आशीष। आशीष शब्द से सामान्यमेव रूपम, किंतु प्रथमा एक वचने अत्र ट न भवति, र भवति। र स्थाने विसर्गः लेखनं भवति, अतः श अस्ति मूर्धन्य श, तस्य स्थाने विसर्ग लेखनं।
किन्तु किं भवति विसर्गात् पूर्वम् आशि शी अस्ति तत्र दीर्घः भवति। शकारान्त स्त्रीलिंग आशीष शब्दः। शकारान्त स्त्रीलिंगे आशीष शब्दः। प्रथमा एक वचन आशीः न आशीः शीः शी दीर्घ आशीः आशीषौ आशीषः प्रथमा। आशीः आशीषौ आशीषः प्रथमा। दीर्घ केवलम वन टाइम, पूरे लाइफ टाइम में एक ही बार दीर्घ होगा। आशीः अत्रैव, अन्यच विसर्गः। आशीः आशीषौ आशीषः प्रथमा। आशीः आशीषौ आशीषः प्रथमा। आशीषम् आशीषौ आशीषः द्वितीया। आशीषम् आशीषौ आशीषः द्वितीया। सुंदरम, बहु उत्तमं, धन्यवादः। पश्यन्तु, बहु पीडितवान् अहं, बहु कष्टं दत्तवान् भवतां कृते। अधुना सरलता अस्ति। नपुंसकलिङ्गं सर्वेभ्यः सरलं, किमपि कष्टं नास्ति। बृहत् बृहति बृहन्ति प्रथमा, बृहत् बृहन्ति बृहत् बृहति बृहन्ति द्वितीया। गृहं गृहे गृहाणि प्रथमा, गृहं गृहे गृहाणि द्वितीया। फलं फले फलानि प्रथमा, फलं फले फलानि द्वितीया। नाम नामनि नामानि प्रथमा, नाम नामनि नामानि द्वितीया। वपुः वपुषी वपुषि प्रथमा, वपुः वपुषी वपुषि द्वितीया। मनः मनसि मनांसि प्रथमा, मनः मनसि मनांसि द्वितीया। अत्र सर्वाणि रूपाणि स्मरणे सरलानि सन्ति, सत्यं खलु? आम्। अतः एवं प्रकारेण एतानि रूपाणि सन्ति, एतेषाम् अभ्यासं वयं कुर्मः। कदाचित् मनसि प्रश्नः आगमिष्यति, महोदय किमर्थम् एतावान् भेदः आशीः आशीषौ आशीषः आशीषम् आशीषौ आशीषः, अथवा धीमान् धीमन्तं धीमन्तौ धीमतः, महान्तं महान्तौ महतः प्रश्नः भवति। किन्तु अत्र विशेषतार्थं सर्वं किञ्चित् भिन्नं भवतु, अधिकः भवतु अभ्यासः शब्दराशिः, एतदर्थम् अस्ति। यदि नपुंसकलिङ्गवत् प्रथमा द्वितीया रूप समानता भवति तर्हि अर्थ अवगमने किञ्चित् परिश्रमः अधिकः भवति। रूपं भिन्नम् अस्ति तर्हि अर्थ अवगमने कष्टं न भवति। तर्हि एवं प्रकारेण द्वितीया विभक्त्याः रूप स्मरणे अभ्यासं कुर्मः। अभ्यासं लिखतः हलन्त शब्दानां द्वितीयान्त रूपाणि लिखत। अभ्यासः 37। वणिक् प्रातिपदिकं वणिज्, वणिक् वणिजौ वणिजः प्रथमा। अत्र सूचना अस्ति हलन्त शब्दानां द्वितीयान्तानि, द्वितीया विभक्ति अन्त, द्वितीयान्तानि रूपाणि लिखत। द्वितीयायां किं रूपम्? वणिजं वणिजौ वणिजः। वणिजं वणिजौ वणिजः द्वितीया। गोमत् गोमत् प्रातिपदिकम्। गोमत् शब्दस्य प्रथमायां रूपाणि तथा द्वितीयायां रूपाणि कः वदति? गोमत् शब्दः। अस्तु, धीमत् शब्दस्य वदन्तु। अहं वदामि वा? धीमन्तौ धीमन्तः। धीमान् धीमन्तौ धीमन्तः। धीमन्तः। हाँ, तर्हि गोमत् शब्दस्य गोमान् गोमान् गोमान्तौ गोमन्तौ गोमन्तः। हाँ, एवमेव सम्यक् अस्ति। मत दृष्ट्वा अंतिमं दृष्ट्वा रूप समानता भवति। गोमत प्रथम बारम आगत शब्द, ऐसे बहुत सारे शब्द पहली बार आएंगे, किंतु शब्दस्य प्रकारः पूर्वम् आगतः अस्ति। धीमान् एवमेव गोमत, गोमान्
गोमन्तौ गोमन्तः प्रथमा। समीचीनम्। स्वयं कर्तुं शक्नुवन्ति अभ्यासम्। 11 क्रमाङ्के पश्यतु। विद्वस् विद्वान् विद्वांस विद्वांसः प्रथमा। विद्वान् विद्वांसौ विद्वांसः प्रथमा। विद्वांसं विद्वांसौ विदुषः द्वितीयायां भवति विदुषः। एतत् अहं चैट् बाक्स् मध्ये स्थापयिष्यामि। अधुना एव लिखामि, भवतां सुविधार्थम् एतद् आवश्यकम्। विद्वान् विद्वांसौ विद्वांसः प्रथमा। विद्वांसं विद्वांसौ विदुषः द्वितीया। अत्र अवधानं विदुषः द्विवचन द्वितीया बहुवचने। प्रातिपदिकमस्ति विद्वस्। किं प्रातिपदिकमस्ति? विद्वस्। विद्वान् विद्वांसौ विद्वांसः प्रथमा। विद्वांसं विद्वांसौ विदुषः विदुषः द्वितीया। विदुषकः नास्ति, विदुषः। एवमेव अन्यः एकः शब्दः अस्ति पुंस्। पुमान् पुमांसौ पुमांसः प्रथमा। पुमांसं पुमांसौ पुंसः प्रातिपदिकमस्ति पुंस्। महोदय। हाँ, पुमान् पुमांसौ पुमांसः प्रथमा। पुमांसं पुमांसौ पुंसः द्वितीया। वदतु श्वेता महोदय, किं वदति? महोदय एक प्रश्न है। हाँ। आपने बोला कि नया जो गोमत शब्द है, हाँ, तो इस तरह के अलग अलग शब्द तो आएंगे, लेकिन वह महत की तरह होगा कि मरुत की तरह होगा, वो कैसे पहचानेंगे? हाँ, गोमान होगा कि गोमत होगा प्रथमा है एक वचन में? देखिए, मत वत अंत में आ रहे हैं ना, मत, वो सभी एक कैटेगरी में जाएंगे। गोमत, बलवत, बुद्धिमत, धनवत, श्रीमत, जितने भी आएंगे मत वत वाले आएंगे, वो सब एक ही कैटेगरी में जाएंगे। उनकी कैटेगरी चेंज नहीं होगी। और ऐसे शब्द बहुत आएंगे। तो दूसरा है गोमान बोला ना आपने, तो वो तो महान की तरह हुआ। नहीं, गोमान महान की तरह हुआ। गोमान बलवान की तरह नहीं होगा, बुद्धिमान की तरह नहीं हो रहा है। महान मरुत की तरह नहीं होगा। मरुत की तरह नहीं, वही मैं बता रहा हूँ। एक बार सुन लीजिए जो मैं बता रहा हूँ। 4 भेद मैंने आपको पढ़ाए हैं जी। बलवत, बुद्धिमत, बुद्धिमत के समान गोमत है कि नहीं है? अच्छा, बुद्धिमत की तरह होगा। बुद्धिमत और बलवत ऐसे ही गोमत है कि नहीं है? जी।
तो गोमत की समानता महत के समान है या गोमत के बलवत के समान है, बुद्धिमत के समान? अच्छा, गोमत अंत में मत है और महत में अंत में हत। महान जैसा दूसरा और कोई शब्द नहीं है, आपके सिलेबस में तो नहीं है जी। महान एक ही शब्द है। ऐसे मरुत शब्द है, वैसे 2-3 ही शब्द है, मरुत, भूभृत और महीभृत आपके पाठ्यक्रम में, और शब्द आएंगे लेकिन आपके पाठ्यक्रम में नहीं है। अच्छा, तो बच गए 2 ही शब्द आपके लिए, पचत, लिखत, खादत। उसमें क्रियापद के शब्द आएंगे जो वर्तमान काल के हैं, शत्रु प्रत्यय, पचन, पचंतौ, पचंतः। और दूसरे बच गए भवत वाले अथवा बुद्धिमत, बलवत, शक्तिमत, श्रीमत, ऐसे। जी जी, समझ में आ गया। तो बाकी जो शब्द ऐड होंगे मत या वत अंत वाले हैं, वो सब के सब यहाँ ऐड होंगे। महोदय महोदय, महोदय, हाँ जी, बलवत, बुद्धिमत, शक्तिमत की तरह धीमत और गोमत भी हो जाएगा ना? हाँ बिल्कुल बिल्कुल, धीमत और गोमत भी हो जाएगा। अच्छा अच्छा, धन्यवाद महोदय। अस्ति समाधानम अवनी महोदय? आम महोदय, अन्येषां सर्वेषाम् अस्ति? अधुना पश्यन्तु, अग्रिमः अभ्यासः अस्ति 38। अत्र विभक्ति परिवर्तनं। कविः प्रथमा, कविं द्वितीया, रविः प्रथमा, रविं द्वितीया, हरिः प्रथमा, हरिं द्वितीया। अहम् आह्वयामि, वाक्यमस्ति, अहं कविः आह्वयामि, अहं रविः आह्वयामि, अहं हरिः। तर्हि वाक्यं शुद्धं करणीयम्। अहं कविं रविं हरिं च आह्वयामि। अहं कविं रविं हरयः च आह्वयामि। आह्वयामि नहीं, आह्वयामि। आह्वयामि। हाँ, किंतु कवि शब्दस्य विभक्ति ही भिन्ना अस्ति। कविं कर दिया ना, हरि शब्दस्य हरिं, हरयः नहीं होगा, कविं रविं हरिं। अथवा विभक्ति अंत में लगानी है, अहम कवि रवि हरीन आह्वयामि, किंतु तत् भिन्नम। अधुना तादृशम अभ्यासम अत्र न कुर्मः। अधुना प्रारंभिक स्तरे स्मः। कविः कविं, रविः रविं, हरिः हरिं। अभी मिक्स नहीं करेंगे, स्टेप बाय स्टेप गच्छामः। यस्य शब्दस्य प्रथमा अस्ति तस्य द्वितीया परिवर्तनम्। एकवचनम् अस्ति एकवचने परिवर्तनं, बहुवचनम् अस्ति बहुवचने। एतानि वाक्यानि कर्तुं शक्नुमः वयम्? आचार्य। अभ्यासः 38 अत्र पर्यन्तं कुर्मः। अधुना समयः भवति, विलम्बः भवति, अतः अधिकं न स्वीकरोमि, किन्तु 38 पर्यन्तं वयम् अभ्यासं पर्यन्तम् अभ्यासं वयं गृहे कृत्वा आगच्छामः। अग्रे 39 अभ्यासं वयं वर्गे एव पुनः पश्यामः। 38 अभ्यासे अपि लेखने कुत्रचित् कष्टं भवति, अवगमने कष्टं भवति, तर्हि वर्गे वयं चर्चां करिष्यामः। सम्यक्? अधुना वयम् अत्र वर्गं सम्पन्नं कुर्मः। प्रश्नः अस्ति तर्हि वर्ग शान्तिमन्त्रानन्तरं स्वीकुर्मः। सम्यक् उपविशामः। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु कामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर सर्वेभ्यो नमो नमः।
नमो नमः स्वागत। नमो नमः। नमो नमः आचार्य। नमः आचार्य। नमो नमः हाँ आचार्य। स्वागत।